श्री आदिशंकरकृत हनुमत्स्तोत्रम्। वीताखिल विषयच्छेदं जातानन्दाश्रु पुलकमत्यच्छम् सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यम्। तरुणारुणमुखकमलम् करुणारसपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमान मञ्चनाभाग्यम्। शम्बरवैरी शरातिगमम्बुज दलविपुललोचनोदारम् कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमलम्बे। शम्बरवैरी शरातिगमम्बुज दलविपुललोचनोदारम् कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमलम्बे। दूरीकृतसीतार्तिः प्रकटीकृतराम वैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः। वानरनिकराध्यक्षम् दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षम् पवनतपः पाकपुञ्जमद्राक्षम्। एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। इति श्रीमच्छङ्कराचार्य विरचितम् हनुमत् पञ्चरत्नं सम्पूर्णम्।